म् अथ श्रीमृत्युञ्जयस्तोत्रम् रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं शिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकं क्षिप्रदग्धपुरत्रयं त्रितशालयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै पञ्चपादपपपुष्पगन्धिपदाम्बुजद्वयशोभितं भाललोचनजातपावकदग्धमन्मथ विग्रहं भस्मदिग्धकलेवरं भवनाशिनं भवमव्ययं चन्द्रशेखरमाश्रये मम किं करिष्यति वैयम यम मत्तवारणमुख्यचर्मकृतोत्तरीय पङ्कजासनपद्मलोचनपूजिताङ्घ्रिसरोरुहं देवसिद्धतरङ्गिणीकरसिक्तशीतजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः कुंडली वृषवाहनं नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यक्षराजसखं भगाक्षिहरं भुजङ्गविभूषणं शैलराजसुतापरिष्कृतचारुवामकलेवरं क्ष्वेडनीलगलं क्ष्वेडनीलगलम् मृगधारिणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै भेषजम् भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशिनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्तिफलप्रदं निखिलाघसङ्गनिभर्हनं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भक्तवत्सलमर्चतां निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेयमनुपमम् भूमिवारि भोहुताशन हुताश न स्वाकृतिं चन्द्रशेखरमाश्रये ममकिं करिष्यति वै विश्वसृष्टिविधायिनं पुनरेव पालन तत्परं संहरन्तमथ प्रपञ्चमशेषलोकनिवासिनं गणनाथयूथसमावृतं चन्द्रशेखरमाश्रये मम करिष्यति वै रुद्रं पशुपतिं स्थानुं नीलकण्ठमुमापतिं नमामि शिरसा शिरसादेवं किम् नो मृत्युः करिष्यति कालकण्ठं कलामूर्तिं कालाग्निं कालनाशनं नमामि शिरसा शिरसादेवं किम् नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवम् नमामि शिरसा शिरसादेवं किम् नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपदकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति इति श्रीमृत्युञ्जयस्तोत्रं सम्पूर्णम् ओ